वैशाखे मासकृष्णायां दशम्यां मन्दवासरे पूर्वाभाद्रा प्रसूताय मङ्गलं श्रीहनुमते करुणारसपूर्णाय फलपूपप्रियाय च माणिक्यहारकण्ठाय मङ्गलं श्रीहनुमते सुवर्चलाकळत्राय चतुर्भुजधराय च उष्ट्रारूढाय वीराय मङ्गलं श्रीहनुमते दिव्यमङ्गलदेहाय पीताम्बरधराय च तप्तकाञ्चनवर्णाय मङ्गलं श्रीहनुमते भक्तरक्षणशीलाय जानकीशोकहारिणे सृष्टिकारणभूताय मङ्गलं श्रीहनुमते रम्भावनविहाराय गन्धमादनवासिने सर्वलोकैकनाथाय मङ्गलं श्रीहनुमते पञ्चाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय मङ्गलं श्रीहनुमते हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणः सकः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताचोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठेन्नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्।